महालक्ष्म्ये नमः। अथ पुत्रप्राप्तिकरं श्रीमहालक्ष्मीस्तोत्रम्। ॐ अनाद्य अन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। व्यक्ताव्यक्तस्वरूपेण कृतस्नं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। भक्तानन्दप्रदां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। अन्तर्याम्यात्मना विश्वमापूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। सर्पदैत्यविनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। भुक्तिं मुक्तिं च या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीं। इति श्रीकरवीरमाहात्म्ये पाराशरकृतं पुत्रप्राप्तिकरं श्रीमहालक्ष्मीस्तोत्रं सम्पूर्णम्। श्रीमहालक्ष्म्यै नमः।